नमस्काराः। अहं गोपालप्रसादशर्मा, श्रीलालबहादुरशास्त्री राष्ट्रीयसंस्कृतविद्यापीठे वेदविभागे सह आचार्यः अस्मि। अस्याम् EPG पाठशालायां सर्वेषां स्वागतम्। अस्य पाठ्यांशस्य नाम ऋग्वेदः, पत्रस्य नाम पूष्णः सूक्तं वरुणसूक्तं च। ऋग्वेदे अनेकानि सूक्तानि सन्ति। ऋग्वेदस्य षष्ठमण्डलस्य 53तमं सूक्तं पूष्णः सूक्तम् इति नाम्ना व्यवह्रियते। अस्य सूक्तस्य भरद्वाजऋषिः प्रथमतः सप्तमन्त्राणां गायत्रीछन्दः, अष्टममन्त्रस्य अनुष्टुप्छन्दः, नवमदशमयोः गायत्रीछन्दः, पूषादेवता, जपे विनियोगः। ऋग्वेदस्य सप्तममण्डलस्य 88तमं सूक्तं वरुणसूक्तम् इति नाम्ना व्यवह्रियते। अस्य सूक्तस्य वसिष्ठः ऋषिः, वरुणो देवता, त्रिष्टुप्छन्दः, उक्थे तृतीयसवने इदं सूक्तं विनियुक्तम् अस्ति। पूष्णः सूक्तस्य प्रथममन्त्रस्य पाठः। वयमुत्वा पथस्पते रथन्न वाजसातये धिये पूषन्न युज्महि। पूष्णः सूक्तस्य प्रथममन्त्रस्य पदपाठः। वयम् उ इति त्वा पथः पते रथं न वाजसातये धिये पूषन् अयुज्महि। पूष्णः सूक्तस्य प्रथममन्त्रस्य अन्वयः। पथः पते पूषन् धिये वाजसातये वयम् उ रथं न त्वा अयुज्महि। पूष्णः सूक्तस्य प्रथममन्त्रस्य भावार्थः। हे अध्वनः स्वामिन्, पूषन् अध्वनि मनुष्याणां गच्छतां पूषा रक्षिता, तेन अयं पथस्पतिः इत्युच्यते। कर्मार्थम् अन्नभजनाय वयं रथमिव त्वां युक्तं कुर्मः। अस्मिन् मन्त्रे उ इति पदपूर्णः एवार्थो वा। पूष्णः सूक्तस्य द्वितीयमन्त्रस्य पाठः। अभिनो नर्यं वसुवीरं प्रयतदक्षिणं वामं गृहपतिं नय। पूष्णः सूक्तस्य द्वितीयमन्त्रस्य पदपाठः। अभि नः नर्यं वसु वीरं प्रयत दक्षिणं। पूष्णः सूक्तस्य द्वितीयमन्त्रस्य अन्वयः। नः नर्यं वसु वीरं प्रयत दक्षिणं वामं गृहपतिम् अभिनय। पूष्णः सूक्तस्य द्वितीयमन्त्रस्य भावार्थः। हे पूषन्, अस्मान् नृभ्यो हितं धनं प्राप्तुं वीरयति शत्रून् इति वीरः तं रणे शूरं दत्तदक्षिणं वननीयं यज्ञगृहस्य स्वामिनं प्रापय मह्यं देहि इत्यर्थः। पूष्णः सूक्तस्य तृतीयमन्त्रस्य पाठः। अदित्सन्तं चिदाघृणे पूषन् दानाय चोदय पणेश्चिद् विम्रदा मनः। पूष्णः सूक्तस्य तृतीयमन्त्रस्य पदपाठः। अदित्सन्तं चित् आघृणे पूषन् पणेश्चिद् विम्रदा मनः। पूष्णः सूक्तस्य तृतीयमन्त्रस्य पदपाठः। अदित्सन्तं चित् आघृणे पूषन् दानाय चोदय पणेः चित् विम्रद मनः। पूष्णः सूक्तस्य तृतीयमन्त्रस्य अन्वयः। आघृणे
पूषन् अदित्सन्तं चित् दानाय चोदय पणेः चित् मनः विमृद। पूष्णः सूक्तस्य तृतीयमन्त्रस्य भावार्थः। हे आघृणे, घृणिः दीप्तिः सा आगता उपजाता यस्य स आघृणिः। पूषन् अदातुम् इच्छन्तम् अपि पुरुषम् अस्मभ्यं दानार्थं प्रेरय। वणिजः अपि मनः चित्तं विविधं मृदु कुरु। अदानशीलस्य चित्तं दानाभिमुखं कुरु इत्यर्थः। पूष्णः सूक्तस्य चतुर्थमन्त्रस्य पाठः। विपथो वाजसातये चिनुहि विमृधोजहि साधन्ता मुग्रनो धियः। पूष्णः सूक्तस्य चतुर्थमन्त्रस्य पदपाठः। विपथः वाजसातये चिनुहि विमृधः जहि साधन्ताम् उग्र नः धियः। पूष्णः सूक्तस्य चतुर्थमन्त्रस्य अन्वयः। उग्रपथः वाजसातये विचिनुहि मृधः विजहि नः धियः साधन्ताम्। पूष्णः सूक्तस्य चतुर्थमन्त्रस्य भावार्थः। हे पथाम् उपरि क्रूर अप्रसह्य मार्गान् अन्नसम्भजनाय शोधितान् कुरु। अन्नार्थं गतैः अस्माभिः सह ये सङ्ग्रामं चिकीर्षन्ति तान् विनाशय। अस्माकं धियः प्रज्ञाः अभिलाषाः वा सिद्ध्यन्तु। धीरिति प्रज्ञा नाम। पूष्णः सूक्तस्य पञ्चममन्त्रस्य पाठः। परितृन्धि पणीनामारया हृदया कवे अथेमस्मभ्यं रन्धय। पूष्णः सूक्तस्य पञ्चममन्त्रस्य पदपाठः। परितृन्धि पणीनाम् आरया हृदया कवे अथ ईम् अस्मभ्यं रन्धय। पूष्णः सूक्तस्य पञ्चममन्त्रस्य अन्वयः। कवे पणीनां हृदया आरया परितृन्धि अथ ईम् अस्मभ्यं रन्धय। पूष्णः सूक्तस्य पञ्चममन्त्रस्य भावार्थः। हे क्रान्तदर्शिन् पूषन् वणिजां हृदयानि आरया सर्वतो हिन्धि विद्य। स्तोत्रस्याग्रे तीक्ष्णो लोहकीलकः आरा इत्युच्यते। तया अयज्वनां वणिजां हृदयानि हृदये वा विद्य इत्याशयः। अनन्तरम् एनान् अस्माकं वशं नय। पूष्णः सूक्तस्य षष्ठमन्त्रस्य पाठः। विपूषन्नारयातुद पणेरिच्छ हृदि प्रियम् अथेमस्मभ्यं रन्धय। पूष्णः सूक्तस्य षष्ठमन्त्रस्य पदपाठः। वि पूषन् आरया तुद पणेः इच्छ हृदि प्रियम् अथ ईम् अस्मभ्यं रन्धय। पूष्णः सूक्तस्य षष्ठमन्त्रस्य अन्वयः। पूषन् आरया पणेः वि तुद हृदि प्रियम् इच्छ अथ ईम् अस्मभ्यं रन्धय। पूष्णः सूक्तस्य षष्ठमन्त्रस्य भावार्थः। हे पूषन् प्रतोदेन स्तोत्रस्य अग्रभागस्थितेन लोहकीलकेन पणेः हृदयं विविध्य तस्य पणेः हृदये अस्मभ्यम् अनुकूलम् इष्टं वाधनम् इच्छ। अनन्तरं त्वम् एनान् अस्माकं वशं नय। पूष्णः सूक्तस्य सप्तममन्त्रस्य पाठः। आरिख किकिरा कृणु पणीनां हृदया कवे अथेमस्मभ्यं रन्धय। पूष्णः सूक्तस्य सप्तममन्त्रस्य पदपाठः। आरिख किकिरा कृणु पणीनां हृदया कवे। पूष्णः सूक्तस्य सप्तममन्त्रस्य अन्वयः। कवे पणीनां हृदया आरिख किकिरा कृणु अथ ईम् अस्मभ्यं रन्धय। पूष्णः सूक्तस्य सप्तममन्त्रस्य भावार्थः। हे क्रान्तदर्शिन् प्राज्ञ पूषन् वणिजां हृदयानि स्तोत्रस्य अग्रभागस्थितेन कीलकेन आलिख
विलिखेत्यर्थः। किकिराणि च कुरु। किकिरेति शब्दानुकरणं। विकीर्णानि कुरु, प्रशिथिलानि कुरु इत्यर्थः। अनन्तरम् एनान् पणीन् अस्माकं वशं नय। पूष्णः सूक्तस्य अष्टममन्त्रस्य पाठः। यां पूषन् ब्रह्मचोदनीमारां बिभर्ष्याघृणे तया समस्य हृदयमा रिख किकिरा कृणु। पूष्णः सूक्तस्य अष्टममन्त्रस्य पदपाठः। यां पूषन् ब्रह्मचोदनीम् आरां बिभर्षि आघृणे तया समस्य हृदयम् आ रिख किकिरा कृणु। पूष्णः सूक्तस्य अष्टममन्त्रस्य अन्वयः। आघृणे पूषन् ब्रह्मचोदनीं याम् आरां बिभर्षि तया समस्य हृदयम् आरिख किकिरा कृणु। पूष्णः सूक्तस्य अष्टममन्त्रस्य भावार्थः। हे आघृणे, घृणिः दीप्तिः, सा आगता उपजाता यस्य सः आघृणिः। तस्य सम्बोधनं पूषन् ब्रह्मणाम् अन्नस्य चोदयित्रीं प्रेरयित्रीम् अथवा अभिलषितसम्पादनेन स्वस्तुतिलक्षणस्य ब्रह्मणः चोदयित्रीं याम् आरां त्वं धारयसि तया आरया प्रतोदेन तोत्रस्य अग्रभागस्थितेन कीलकेन इत्याशयः। सर्वस्य पणेः वणिजः अयज्वनः हृदयम् आलिख। किकिरञ्च कुरु। किकिरशब्दः खर्परस्य वाचकः। श्लक्ष्णानां वा विशरणवतां यः शब्दः तदनुकरणं। खर्पराणि जर्जराणि विशरणवन्ति वा कुरु इत्यर्थः। कानि? पणीनां हृदयानि। पूष्णः सूक्तस्य नवममन्त्रस्य पाठः। याते अष्ट्रा गो ओपशाघृणे पशुसाधनी तस्यास्ते सुम्नमीमहे। पूष्णः सूक्तस्य नवममन्त्रस्य पदपाठः। या ते अष्ट्रा गो ओपशा आघृणे पशुसाधनी तस्याः ते सुम्नम् ईमहे। पूष्णः सूक्तस्य नवममन्त्रस्य अन्वयः। आघृणे ते या अष्ट्रा गो ओपशा पशुसाधनी ते तस्याः सुम्नम् ईमहे। पूष्णः सूक्तस्य नवममन्त्रस्य भावार्थः। हे आगतदीप्ते, पूषन् तव या स्वभूता व्यापिनी आरा प्रकृतत्वाद् रज्जुर्वा कक्ष्यालक्षणा अभीषुलक्षणा वा गो ओपशा। गोशब्देन अत्र गमनाद् अजाः पूष्णः अश्वाः उच्यन्ते। अजादीन् उपगम्य या तिष्ठति सा गो ओपशा। अथवा या गा उपगम्य प्राप्य शेते सा गो ओपशा। गवाम् अजानां सुखकरीत्यर्थः। पशूनां साधयित्री भवति, स्तोतृभ्यो ददातीत्यर्थः। तव स्वभूतायाः तस्याः सुखं वयं याचामहे। सुम्नमिति सुखनाम। पूष्णः सूक्तस्य दशममन्त्रस्य पाठः। उत नो गोषणिं धियमश्वसां वाजसामुत नृवत् कृणुहि वीतये। पूष्णः सूक्तस्य दशममन्त्रस्य पदपाठः। उत नः गोसनिं धियम् अश्वसां वाजसाम् उत नृवत् कृणुहि वीतये। पूष्णः सूक्तस्य दशममन्त्रस्य अन्वयः। उत नः गोसनिं धियम् अश्वसां वाजसाम् उत नृवत् कृणुहि वीतये। पूष्णः सूक्तस्य दशममन्त्रस्य भावार्थः। हे पूषन्, अपि च अस्माकं गवां सनित्रीं गवां सम्भक्त्रीं वा गोसम्बद्धाम् इत्याशयः। प्रज्ञाम् अश्वानामपि सम्भक्त्रीम् अन्नस्यापि सम्भक्त्रीं यथा अन्येषां मनुष्याणां तद्वत् कुरु देहीत्यर्थः। अथवा अस्माकमुपरि धियं प्रज्ञां बुद्धिं वा
गवादीनां दात्रीं कुरु, यथा राजा वा अन्यो वा कस्यचिद् उपरि कुर्यात् तद्वत्। अथवा धीरिति कर्म नाम अस्माकमिदं यागलक्षणं कर्म गवादीनां दातृ कुरु, गवादिफलं कुरु इत्यर्थः। अन्येषामिव मनुष्याणां किमर्थम् अशनाय गवादिजन्योपभोग सम्पत्त्यर्थम् इत्याशयः। अथवा वीतये इति कान्त्यर्थः। इदम् अस्माकं यागलक्षणं कर्म दक्षिणादिसम्बद्धानां गवादीनां सम्भक्तृ आत्मनः कामाय कुरु कामयस्व इत्याशयः। वरुणसूक्तस्य प्रथममन्त्रस्य पाठः। प्रशुन्ध्युवं वरुणाय प्रेष्ठां मतिं वसिष्ठ मीढुषे भरस्व य ईमर्वाञ्चं करते यजत्रं सहस्रसामघं वृषणं बृहन्तम्। वरुणसूक्तस्य प्रथममन्त्रस्य पदपाठः। प्रशुन्ध्युवं वरुणाय प्रेष्ठां मतिं वसिष्ठ मीढुषे भरस्व यः ईम् अर्वाञ्चं करते यजत्रं सहस्रमघं वृषणं बृहन्तम्। वरुणसूक्तस्य प्रथममन्त्रस्य अन्वयः। वसिष्ठ मीढुषे वरुणाय शुन्ध्युवं प्रेष्ठां मतिं प्रभरस्व यः ईम् अर्वाञ्चं करते यजत्रं सहस्रमघं वृषणं बृहन्तम्। वरुणसूक्तस्य प्रथममन्त्रस्य भावार्थः। ऋषिः अत्र आत्मानमेव प्रत्यक्षीकृत्य स्तुतौ नियुङ्क्ते। हे वसिष्ठ, त्वं सेक्त्रे वरुणाय शोधयित्रीं स्वतः एव शुद्धां प्रियतमां स्तुतिं प्रहर। यो वरुणः एनं सूर्यम् अस्मदभिमुखम् अन्तरिक्षे करोति तस्मै वरुणाय स्तुतिं प्रापय। कीदृशं सूर्यं यष्टव्यं बहुधनं कामानां वर्षकं महान्तं दिवि सूर्यमदधात इति ऋक्संहितायां वाजसनेयसंहितायां। वरुणः एव सूर्यं द्युलोके स्थापितवान् इत्याशयः। वरुणसूक्तस्य द्वितीयमन्त्रस्य पाठः। अधान्वस्य सन्दृशं जगन्वा नग्नेरनीकं वरुणस्य मंसि स्वर्यदश्मन् नधिपा अन्धोभि मा वपुर्दृशये निनीयात्। वरुणसूक्तस्य द्वितीयमन्त्रस्य पदपाठः। अध नु अस्य सम्मदृशं जगन्वान् अग्नेः अनीकं वरुणस्य मंसि स्वः यत् अश्मन् अधिपाः उ इति अन्धः अभि मा वपुः दृशये निनीयात्। वरुणसूक्तस्य द्वितीयमन्त्रस्य अन्वयः। अध अस्य वरुणस्य सन्दृशन्नु जगन्वान् अग्नेः अनीकं मंसि यत् स्वः अश्मन् अन्धः अधिपाः मा दृशये वपुः अभि निनीयात् उ। वरुणसूक्तस्य द्वितीयमन्त्रस्य भावार्थः। अधुना अस्य वरुणस्य सन्दर्शनं क्षिप्रं गतवान् अहम् अग्नेः ज्वालालक्षणं सामिधेनीभिः स्तौमि तं वरुणं यष्टुम् इत्यर्थः। यदा वरुणः कल्याणकरम् अभिशवग्रावणि निधीयमानं सोमलक्षणम् अधिपाता भवति तदानीं मम दर्शनाय आत्मीयं रूपम् अभिप्रापयेत्। वरुणसूक्तस्य तृतीयमन्त्रस्य पाठः। आयद्रुहाव वरुणश्च नावं प्रयत्समुद्रमीरयाव मध्यम् अधि यदपां स्तुतिभिश्चराव प्रेङ्ख ईङ्खयावहै शुभे कम्। वरुणसूक्तस्य तृतीयमन्त्रस्य पदपाठः। आ यत रुहाव वरुणः च नावं प्र यत समुद्रम् ईरयाव
मध्यम अधि यत अपां स्नुभिः चराव प्र ईङ्खे ईङ्खयावहै शुभे कम्। वरुणसूक्तस्य तृतीयमन्त्रस्य अन्वयः। यत वरुणः च नावम् आरुहाव समुद्रं मध्यं प्रईरयाव यत अपां स्नुभिः अधि चराव प्रेङ्खे शुभे कं प्रेङ्खयावहै। वरुणसूक्तस्य तृतीयमन्त्रस्य भावार्थः। यदा वरुणे प्रसन्ने सति अहं वरुणश्च उभौ तरणसाधनभूतां नावम् आरूढौ अभूव आरोहानन्तरं च वां तां च नावं यदा समुद्रमध्यस्थानम् उपरि गन्त्रीभिः अन्याभिः अपि नौभिः वर्तावहै आवां तदानीं शोभार्थं नौरूपायां दोलायामेव ऊर्मिभिः इतश्चेतश्च प्रविचलन्तौ सुखं यथा भवति तथा संक्रीडावहै। वरुणसूक्तस्य चतुर्थमन्त्रस्य पाठः। वसिष्ठं ह वरुणो नाव्याधादृशिं चकार स्वपामहोभिः स्तोतारं विप्रः सुदिनत्वे अह्नां यान्नु द्यावस्ततनन्यादुषासः। वरुणसूक्तस्य चतुर्थमन्त्रस्य पदपाठः। वसिष्ठं ह वरुणः नावी आ अधात ऋषिं चकार सु अपाः महः भिः स्तोतारं विप्रः सुदिनत्वे अह्नां यात नु द्यावः ततनन् यात उषसः। वरुणसूक्तस्य चतुर्थमन्त्रस्य अन्वयः। वरुणः ह वसिष्ठं नावि आ अधात ऋषिं महोभिः स्वपाः चकार विप्रः अह्नां सुदिनत्वे स्तोतारं द्यावः यात उषसः यात नु ततनन्। वरुणसूक्तस्य चतुर्थमन्त्रस्य भावार्थः। वरुणः वसिष्ठं स्वकीयां नावि आरोहयत तथा वरुणः तं ऋषिं तेजोभिः स्तुतिकर्तारं शोभनकर्माणं चकार। अपि च मेधावी वरुणः सुदिनानि अहानि अस्मै चकार। वरुणो दिवसानां मध्ये सुदिनत्वे यत्फलत्वेन शोभनदिनत्वं तत्र स्तुतिकर्तारम् अस्थापयत। किं कुर्वन् अस्थापयत इति प्रश्ने सति उच्यते यातो दिवसान् यातीः उषसः उषसोपलक्षिता रात्रिः च क्षिप्रं सूर्यात्मना विस्तारयन् हेति पदपूर्णः। वरुणसूक्तस्य पञ्चममन्त्रस्य पाठः। क्व त्यानि नौ सख्या बभूवुः स चावहे यदवृकं पुराचित् बृहन्तं मानं वरुणस्वधावः सहस्रद्वारं जगमा गृहन्ते। वरुणसूक्तस्य पञ्चममन्त्रस्य पदपाठः। क्व त्यानि नौ सख्या बभूवुः स चावहे इति यत् अवृकं पुरा चित् बृहन्तं मानं वरुण स्वधा वः सहस्रद्वारं जगम गृहं ते। वरुणसूक्तस्य पञ्चममन्त्रस्य अन्वयः। वरुण क्व त्यानि नौ सख्या बभूवुः पुरा यत् अवृकं स चावहे चित् स्वधावः ते गृहं जगम बृहन्तं मानं सहस्रद्वारम्। वरुणसूक्तस्य पञ्चममन्त्रस्य भावार्थः। हे वरुण क्व तानि आवयोः सख्यानि अभवन् इति वरुणमपश्यन्नाह पूर्वस्य कालस्य स्तेन वर्जितम् आत्यन्तिकं यत् सख्यम् आसीत् तदा वां सेवावहे चिदिति पदपूर्णः। अपि च हे अन्नवन् वरुण त्वदीयं गृहं गच्छानि। कीदृशं गृहम् इति प्रश्ने सति उच्यते
महान्तं सर्वभूतजातस्य परिच्छेदकं बहुद्वारं च स्वधा इति अन्ननाम। वरुणसूक्तस्य षष्ठमन्त्रस्य पाठः। य आपिर्नित्यो वरुणप्रियः सन् त्वामागांसि कृणवत्सखाते मात एनस्वन्तो यक्षिन् भुजेम यन्धिष्मा विप्रः स्तुवते वरूथम्। वरुणसूक्तस्य षष्ठमन्त्रस्य पदपाठः। यः आपिः नित्यः वरुण प्रियः सन् त्वाम् आगांसि कृणवत सखा ते मा ते एनस्वन्तः यक्षिन् भुजेम यन्धि स्म विप्रः स्तुवते वरूथम्। वरुणसूक्तस्य षष्ठमन्त्रस्य अन्वयः। वरुण यः नित्यः आपिः प्रियः सन् त्वाम् आगांसि कृणवत ते सखा यक्षिन् ते एनस्वन्तः मा भुजेम मेधावी स्तुवते वरूथं यन्धि स्म। वरुणसूक्तस्य षष्ठमन्त्रस्य भावार्थः। हे वरुण, यो वसिष्ठः नित्यो ज्ञातिः यः पूर्वं प्रियः सन् तव अनिष्टानि अकरोत् सः ते सखा प्रियः अस्तु। हे पूजावन् वरुण, तव स्वभूताः वयं पापफलं मा भुज्महि। वयं त्वत्प्रसादात् पापरहिताः स्याम। मेधावी त्वं च स्तोत्रं कुर्वते वसिष्ठाय ध्रुवं गृहं प्रयच्छ स्मेति पदपूर्णः। वरुणसूक्तस्य सप्तममन्त्रस्य पाठः। ध्रुवासु त्वासु क्षितिषु क्षियन्तो व्यस्मत्पाशं वरुणो मुमोचत अवो वन्वाना अदितेरुपस्थाद्यूयं पात स्वस्तिभिः सदा नः। वरुणसूक्तस्य सप्तममन्त्रस्य पदपाठः। ध्रुवासु त्वा आसु क्षितिषु क्षयन्तः वि अस्मत् पाशं वरुणः मुमोचत अवः वन्वानाः अदितेः उपस्थात यूयं पात स्वस्तिभिः सदा नः। वरुणसूक्तस्य सप्तममन्त्रस्य अन्वयः। ध्रुवासु आसु क्षितिषु क्षियन्तः वरुण त्वा अस्मत् पाशं विमुमोचत अदितेः उपस्थात अवं वन्वानाः यूयं स्वस्तिभिः सदा नः पात। वरुणसूक्तस्य सप्तममन्त्रस्य भावार्थः। नित्यासु आसु दृश्यमानासु कासुचिद् भूमिषु निवसन्तो वयं हे वरुण त्वां स्तुमः। सः वरुणः अस्मत्तः बन्धकं पापं विमुमोक्तु तथा अखण्डनीयायाः पृथिव्याः उपस्थानात् वरुणेन दत्तं रक्षणं सम्भजमानाः वयं स्याम। हे वरुण, त्वम् अविनाशैः सर्वदा अस्मान् रक्षत। क्षयशब्दो निवासवाची। पूष्णः सूक्ते दशमन्त्राः सन्ति। पूषा पथस्पतिः नर्यः आघृणिः इत्यादिरूपेण अस्मिन् सूक्ते स्तूयते। वरुणसूक्ते सप्तमन्त्राः सन्ति। वरुणः राजा इति वाजसनेयसंहितायां दृश्यते। तथा च मन्त्रे आयाति इन्द्रश्च सम्राड् वरुणश्च राजा। वरुणः अस्माकं पाशान् मुञ्चति। इत्थं वरुणस्य माहात्म्यं वरुणसूक्ते स्पष्टरूपेण दृश्यते। सः अस्मान् पापात् मुञ्चतु इत्यपि वरुणसूक्तेषु दृश्यते। नमस्कारः।